નમસ્કાર, આપ જોઈ રહ્યા છો લખત ન્યૂઝ અપડેટ ચેનલ। તમામ સમાચાર અને અપડેટ મેળવવા માટે ચેનલને સબસ્ક્રાઇબ કરો અને બેલ આઇકન પર ક્લિક કરો જેથી તમામ સમાચાર અને અપડેટ તમને મળી રહે। બ્રહ્મશ્રી સંગઠન વઢવાણ દ્વારા સર્વજન હિતાય સર્વજન સુખાય ને ધ્યાનમાં રાખી ત્રિદિવસીય મહાવિષ્ણુ યાગનું આયોજન કરવામાં આવ્યું। नमो देवी निरुते तुभ्यमस्तु स्वाहा निरुतये ओम तत्वाजामि ब्रह्मणा वन्दमान सदा शास्त्रे जजमानो अग्निभिः अहेडमानो वरुणे हवोद्यर्षभूषमान आयुः प्रमुखैः स्वाहा वरुणाय ओम आनोन्युद्भिः शतीनि विरत् रूपादा उच्यते स्वाहा ओम ब्रह्मणोस्य मुखमासीत् बाहुराजन्याकृतः ऊरोतदशैश्यः पदव्याघ्रुशूद्रो अजायत स्वाहा ओम चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुसप्राणसमुखादभिरजायत स्वाहा ओम नाभ्याशिरङ्गैथगोषैष्णोद्योः समवतला पद्या भूमिदिशा श्रोत्रात् तथा लोकात् अर्पयन् स्वाहा ओम चतुर्मुखेन हविषा देवाय नमतन्वसन्तो स्यासीनाज्यं ग्रीष्मैमः श्रद्धवे स्वाहा ओम सप्तस्या संवरिधे सप्तसमिधाः कृताः देवाजन्यग्नन्धन्वाना अवनन् गुरुघं वसुं स्वाहा ओम जग्नेन यज्ञमय धन्धदेवासानि धर्माणि प्रथमान्यासन्न ते अनागं महिमानः सजन्दजग्रपूर्वे साध्याः सन्ति ओम वैदिकं सोमव्रते तव मनस्पनुको विव्रतः प्रजावन्तः सुचेमहि स्वाहा ओम सोमाय स्वाहा ओम तमेशानं जगतस्थ सुखस्पतिं धियञ्जलि